गर्भाधानस्तु कालस्तु ऋतुकालः प्रचोदितः ऋतुकाले स्त्रियं गच्छन् पुरुषः फलमष्टुते इदानीं गर्भाधानसंस्कारः निरूप्यते तदर्थं पुरुषः स्वकीयं वीर्यं स्त्रीयोनिमध्ये स्थापयति तदेव गर्भाधानः इति उच्यते गर्भाधानमिति तस्य कालः कः इति उच्यते विवाहानन्तरं यदा स्त्री ऋतुकालं प्राप्नोति ऋतुकालं नाम रजोदर्शन अनन्तरं रजोदर्शनकालः 5 दिनपर्यन्तम् अनन्तरं स्त्रीणां सम्पर्कं पुरुषः कुर्यात् ऋतुकालः इति उच्यते रजोदर्शन आहत्य 16 दिनपर्यन्तं ऋतुकालः इति उच्यते अतः तस्मिन् ऋतुकाले एव स्त्रीणां सहयोगः भवेत् तदानीमेव पुरुषाणां कृते उत्तमपुत्रप्राप्तिः भवति अन्यथा न भवति इति बहुकालं पर्यालोच्य बहुकालं संशोध्य अयं निर्णयः प्राचीनैः कृतो वर्तते अतः इतः परं पुनः तस्मिन् विषये चर्चा अनावश्यकी भवति एतत् सर्वं समालोचितवन्तः इदानीं कदाचित् अस्माभिः दृश्यते शिशोः पुनः अङ्गवैकल्यादिकं वयं पश्यामः बुद्धिवैकल्यं पश्यामः अनन्तरं पुनः कथने क्लेशः भवति वाक्शुद्धिः न भवति एतस्य सर्वस्यापि मूलं कारणं किम् इति चेत् अयमेव यथा योग्य ऋतुकाले पुरुषस्त्रीणां सहयोगः सम्पर्कः नैव सञ्जातः तथैव पुत्राणां विकृतरूपेण पुत्राणाम् उत्पत्तिः जायते एतद् न ज्ञायते इदानीं विवाहानन्तरम् अस्माभिरुच्यते दशमी मध्ये विवाहः भवति एकादशी दिनमध्ये मास्तु इति उच्यते अमावास्यायां पूर्णिमायाम् इत्यादि दिनानि पुनः उत्तरत्र उच्यन्ते अत्रैव तन्मास्तु इति कथ्यते चेदपि नैव शृण्वन्ति पुरुषाणां शिशूनाम् उत्पत्तिर्भवति आजीवनं कष्टमनुभूयते मानसविकृतिः अपि भवति वा मानसविकृतिः भवति तदपि यदि ग्रहणकाले वा अमावास्यायां वा तदानीं यदि स्त्रीसंयोगः भवति तदानीं शिशोः मानसविकृतिः भवति अतः विचार्य सर्वं करणीयं तदर्थम् इन्द्रियनिग्रहः आवश्यको भवति परन्तु तथा न क्रियते अनन्तरम् आजीवनं यावत् कष्टम् अनुभूयते तादृशशिशुं स्वीकृत्य मेण्टलि डिसार्डर् इत्युक्त्वा अतीव मेण्टलि डिसार्डर् इत्युक्त्वा अतीव कष्टम् अनुभवन्ति मातापितरौ पुनः अतः तथा न भवेत् इति उच्यते ऋतुकाले स्त्रियं गच्छन् पुरुषः फलमश्नुते अत्र अंगिराः ऋतौ गच्छन् विधिवत् जुह्वन्नग्नोतु कालयोः स्नानं कुर्वन् यथाशक्त्या स्नानं सन्ध्यां जपादिकं ब्रह्मणो ब्रह्मलोकात्तु च्यवते नैव कुत्रचित् शास्त्रविधिमनुसृत्य यः ब्राह्मणः ऋतुकाले एव स्वस्त्रीगमनं करोति एवं शास्त्रविधिमनुसृत्य प्रातःकाले तथा सायंकाले च अग्नौ औपासनकार्यं करोति यः ब्राह्मणः वैश्वदेवं यः करोति तस्य पुनः उत्तमरूपेण पुत्रप्राप्तिर्भवति
यथाशक्ति दानमपि करणीयं भवति। दानम् अपि किञ्चित् दानमपि आहारस्य वा पत्रस्य वा पुष्पस्य वा फलस्य वा अन्नस्य वा किञ्चित् दानं प्रतिदिनम् आवश्यकं। प्रतिनित्यं स्नानं विधाय सन्ध्यावन्दनम् अनन्तरं बहवः मन्त्राः उल्लिखिताः सन्ति। इदानीम् अस्माकं मध्वाचार्यैः तन्त्रसारसङ्ग्रहः इति कश्चन ग्रन्थः तैर्विरचितो वर्तते। तस्मिन् ग्रन्थे 72 मन्त्राः उल्लिखिताः सन्ति। तस्य ऋषिः देवता छन्दः इत्यादिकं सर्वं लिखितं वर्तते। युगे पुनः ब्राह्मणानां कृते यदि ज्ञानम् आरोग्यम् आवश्यकं सुखप्राप्तिः आवश्यकी चेत् तर्हि वेदव्यासमन्त्रस्य कृष्णमन्त्रस्य च जपः अवश्यं विधेयः इत्युच्यते। विशेषरूपेण कलौ कलियुगमध्ये पुनः कृष्णमन्त्रः तथा वेदव्यासमन्त्रः विशेषरूपेण फलं ददाति। अतः तयोर्मन्त्रयोः जपः अवश्यं करणीयः। ब्राह्मणस्तु स्नानं विधाय अनन्तरं सन्ध्यावन्दनादिकं विधाय तत्र गायत्रीम् अनुतिष्ठति सः। अस्माकं प्रदेशे दक्षिणदेशे अस्माकं माध्वानां मध्ये अयं क्रमो वर्तते। गायत्र्याः त्रिगुणं प्रोक्तं नारायण अष्टाक्षरम् इति। अतः नारायण अष्टाक्षरमन्त्रस्य जपः गायत्र्याः त्रिगुणं क्रियते अस्माभिः। 10 गायत्री यदि क्रियते तर्हि 30 नारायणाष्टाक्षरमन्त्रस्य जपः करणीयो भवति। अनन्तरं धन्वन्तरी मन्त्रः आरोग्यार्थम् उपलभ्यते। तथैव वेदव्यासमन्त्रः हयग्रीवमन्त्रः इत्यादि आहत्य 72 मन्त्राः उल्लिखिताः। तत्र मन्त्राः महामन्त्राः इत्युच्यन्ते। तादृशमहामन्त्राणां जपः प्रतिदिनम् आवश्यकम् इत्युच्यते। तदेव अत्रापि लिखितं दानं कुर्वन् यथाशक्य स्नानं सन्ध्यां जपादिकं। सन्ध्यां विधाय जपादिकमपि करणीयम्। अर्थात् नानामन्त्राणां जपः आवश्यकः। अनन्तरं शास्त्रविहितरीत्या नित्यं नैमित्तिकं यत् कार्यं वर्तते तस्य कार्यस्य समीचीनतया करणं, समीचीनतया तस्य विधानम्। एवं यदि ब्राह्मणः करोति अस्मिन् लोके पुत्रपौत्रादीन् पुत्रपौत्रादीन् सः उपलभ्य अनन्तरं ब्रह्मलोकञ्च प्रेत्य गच्छति। अतः तादृशः पुरुषः उत्तमज्ञानी यदा भवति तमेवं विदित्वा अतिमृत्युमेति नान्यः पन्था विद्यते अयनाय इति श्रुतिः स्पष्टमुक्तम्। अन्यान्यत् करणेन किमपि लाभः अस्माकं न भवति। ब्राह्मणस्य स्नानसन्ध्यादि व्रत जपादिकं करणीयं भवति। वेदस्य अध्ययनम् अध्यापनं, शास्त्रस्य अध्ययनम् अध्यापनम् अनन्तरं विशेषरूपेण ब्रह्मलोकप्राप्त्यर्थम् अर्थात् विष्णोः सायुज्यप्राप्त्यर्थम् अप्रोक्षज्ञानता सिद्ध्यर्थम् अवश्यं शास्त्रज्ञानं सम्पादनीयम्। भगवद्गीतायाः महाभारतस्य आचार्यैः ये ग्रन्थाः विलिखिताः तेषां ग्रन्थानां ज्ञानम् अर्थात् रामायणस्य, महाभारतस्य, भागवतस्य समीचीनं ज्ञानं तत् अस्माभिः सम्पादनीयं भवति इत्युच्यते। ते तादृश तमेवं विदित्वा एवं ज्ञानं प्राप्य अनन्तरं प्रारब्धं भुक्त्वा सः ब्रह्मज्ञानी भवति इति उच्यते। यदि अपरोक्षज्ञानी भवति तर्हि सञ्चितकर्माणि यानि सन्ति तानि सर्वाणि भस्मीभूतानि भवन्ति। उत्तरत्र यत् कर्म क्रियते
तादृशकर्मणः फलं न श्लिष्यते अस्मान्। ओम ब्रह्मसूत्रम् एवं वर्तते चतुर्थाध्याये। ओम तदधिगमे उत्तरपूर्वाघयोः अश्लेष विनाशौ तद्व्यपदेशात् इति ब्रह्मसूत्रं वर्तते। तदधिगमे अर्थात् यदा भगवतः अपरोक्षज्ञानम् आगच्छति तदा उत्तरपूर्वाघयोः अश्लेष विनाशौ, उत्तरस्य कर्मणः अश्लेषः, पूर्वस्य संचितस्य कर्मणः विनाशः। यथेधांसि समिद्धोऽग्निः भस्मसात् कुरुते अर्जुन, ज्ञानाग्निः सर्वकर्माणि भस्मसात् कुरुते तथा इति उक्तम्। अतएव अपरोक्षज्ञानं यदा जायते तदानीं सर्वाण्यपि कर्माणि भस्मानि भवन्ति संचितानि। प्रारब्धं कर्म केवलम् अवशिष्यते, तस्य भोगः भोगेनैव तस्य नाशः भवति इत्युच्यते। अतः इत्युक्ते आचार्य अभिगमे इत्युक्ते ज्ञानाभिगमे। नय अधिगमः इत्यस्य गमुधातुः, गमुधातोः ये ये गत्यर्थकाः ते ते ज्ञानार्थकाः इति नियमः वर्तते। अतः अधिगमः इत्यस्य ज्ञानम् इत्येव अर्थः। तर्हि तद् अधिगमे तद् इत्युक्ते भगवत् तदधिगमे इत्यस्य भगवद्ज्ञाने सम्पादिते इत्यर्थः। अतः तदधिगमे उत्तरपूर्वाघयोः अश्लेष विनाशौ तद्व्यपदेशात् शास्त्रेषु एवम् उक्तम् इति। तद्व्यपदेशात् इत्युक्ते आचार्य तदेव श्रुतिषु एतदुक्तम् इति। कथं कथं भवतां ज्ञातम् इति चेत् तदेव उक्तं मया। अतः एव स्मृतिग्रन्थे भगवद्गीतायां यथेदांसि समिद्धोऽग्निः भस्मसात् कुरुते अर्जुन, ज्ञानाग्निः सर्वकर्माणि भस्मसात् कुरुते तथा इति उक्ते। तमेवं विदित्वा अतिमृत्युमेति नान्यः पन्था विद्यते अयनाय इति श्रुतिरपि एतदेव वदति। तमेवं विदित्वा अतिमृत्युम् एति, अतिमृत्युः कः? अयं संसारः। अतः मृत्युं मृत्युरूपम् एतत् संसारम् अत्येति इति अन्वयः। अतिमृत्यु इति न अतिशब्दस्य एति इत्यत्र अन्वयः। तमेवं विदित्वा मृत्युं संसाराख्यं मृत्युम् अत्येति सः अतिक्रामति इत्यर्थः। अनन्तरं तमेवं विदित्वा अतिमृत्युमेति अन्यः पन्था न विद्यते अयनाय, अयनाय मोक्षाय अन्यः पन्थाः न विद्यते, अन्यः कश्चन मार्गः नास्ति। यदा ज्ञानं सम्पाद्यते तेनैव मोक्षः। कर्मादिकं किम्? एकादशी व्रतम् आसीत् ह्यः, व्रतम् आचर्यते, तीर्थस्नानादिकं क्रियते, गुरूणाम् उपसेवनं क्रियते। एतत् सर्वं करणीयं सत्यं, परन्तु अनेन मोक्षः नैव उपलभ्यते। परन्तु स्मृतिषु एवम् उच्यते। किम् उच्यते? तत्र तीर्थक्षेत्रादीनां दर्शनेन अथवा गोमत्याः कृष्णसन्निधौ, गोमती नदी मध्ये कृष्णसन्निधौ स्नानं कृत्वा सः मोक्षं गच्छति इत्यपि उच्यते। काशीमरणान् मुक्तिः इति वर्तते। परन्तु एतत् सर्वम् अर्थवादवाक्यं, प्राशस्त्यबोधकं वाक्यं। मुक्तिदायकं किम् इति चेत् ज्ञानमेव। तत्र मुक्तो भवति इत्यस्य अर्थः कः इति चेत् पापान् मुक्तिः इत्येव अर्थः। पापात् मुक्तिः भवति, अनन्तरं कर्मणा ज्ञानमातनोति। कर्मणा किं लभ्यते अस्माकम्? इदानीम् इस्कान् मध्येपि पुस्तकस्य विक्रयणं क्रियते, उपवासः क्रियते, जपः क्रियते, अनन्तरं भक्तानां सेवा, गुरूणां सेवा, अनन्तरं तत्र शुद्धीकरणम् इत्यादिकं सर्वमपि क्रियते। यद्यपि एतत् सर्वम् आरम्भकाले करणीयं भवति किञ्चिदिव। एतत् सर्वं कृत्वा
ಅಂತಃಕರಣस्य ಶುದ್ಧಿರ್ಭವತಿ ಇತ್ಯರ್ಥಃ. अस्माकं यद् अन्तःकरणं मनः वर्तते तस्य शुद्ध्यर्थं कर्मणः आवश्यकता वर्तते. उपवासकरणेन तीर्थयात्रा अटनेन च अस्माकं मोक्षः न भवति, किन्तु कर्मणा ज्ञानमातनोति. ज्ञानस्य प्राप्तिर्नाम कथम्? अन्तःकरणस्य शुद्धिर्भवति. अन्तःकरणस्य शुद्धिः इत्यस्य अर्थः कः? सर्फ उपयुज्य किम् अन्तःकरणं क्षालितुं शक्यते वा? नैव. यथा वस्त्रं वयं क्षालयामः तथा भवति वा? न. अन्तःकरणस्य शुद्धिः नाम सहजरूपेण स्वभावरूपेण प्रकृतिरूपेण यदा अस्माकं ज्ञानविषयक इच्छा जागर्ति, ज्ञानविषयक इच्छा उत्पद्यते, उत्कट आशा यदि आविर्भवति, तर्हि अस्माकम् अन्तःकरणं किञ्चित् शुद्धम्. पुनः पुनः भागवतं पठनीयं, भागवतं श्रवणीयम् इत्येव यदि मनसि पुनः पुनः इच्छा यदि भवति, तर्हि अस्माकम् अन्तःकरणं किञ्चित् किञ्चित् अधिकतया शुद्धं भवति इत्येव अर्थः. शुद्धे अन्तःकरणे भगवान् प्रतिभाति इति वर्तते. यदा अन्तःकरणस्य शुद्धिर्भवति तदानीं ज्ञानम् उपलभ्यते. गुरुं प्रति गत्वा तद्विद्य प्रणिपातेन परिप्रश्नेन सेवया उपदेक्ष्यन्ति ते ज्ञानं ज्ञानिनः तत्त्वदर्शिनः इतिवत् तत्र गत्वा गुरुसमीपं गत्वा शुश्रूषादिना तम् उपसृत्य अनन्तरं ज्ञानं लभ्येत, ज्ञानम् अस्माकं लभते. अनेनैव ज्ञानेनैव परं पदम्. यदा ज्ञानमागच्छति भगवत् सर्वोत्तमत्वज्ञानम्, अयं श्रीकृष्णः जगति सर्वोत्तमः वर्तते, जगतः सृष्ट्यादिकं स एव करोति, सृष्टिस्थितिलयनियमन ज्ञानाज्ञानबन्धमोक्षकारणं साक्षात् भगवान् श्रीकृष्णः. दोषातिदूरः सः अनंत अनवद्य कल्याण गुण परिपूर्णत्व ज्ञानवान् अयं श्रीकृष्णः इति अनंत गुण परिपूर्णः सर्वदोष विवर्जितः इति यदा निश्चित ज्ञानम् अस्माकं मनसि भवति, तर्हि अस्माकं मोक्ष अपरोक्ष ज्ञानम् उपलभ्यते इत्युच्यते. अदेव अतः ब्रह्म अत्र अत एव किम् उक्तं ब्राह्मणो ब्रह्मलोकात्तु नैव कुत्रचित् पात्यते. यदि एतादृशं ज्ञानं यदि सम्पाद्यते तर्हि ब्रह्मलोकं सः गच्छति. पुनः ब्रह्मसूत्रं वर्तते, न स पुनरावर्तते न स पुनरावर्तते इति. पुनः अस्मत्प्रदेशं प्रति आवृत्तिः न भवति, मोक्षे एव सः उपस्थितो भवति इत्युच्यते. ऋतुकालाभिगमने फलम् एवं प्रदर्शितं दोषं पराशरस्त्वाह ऋतुकालव्यतिक्रमे. ऋतुकाल अभिगमने फलं किम्? एतदुक्तं सत्पुत्र प्राप्तिः सत्सन्तान प्राप्तिः एतदेव फलम् इति उक्तं. दोषं पराशरस्त्वाह ऋतुकाल व्यतिक्रमे. ऋतुकालम् अतिक्रम्य यदि स्त्री समागमः क्रियते तर्हि कः दोषः इति साक्षात् पराशरः वदति, उक्तवान्. ऋतस्नातां तु यो भार्यां सन्निधौ नोपगच्छति घोरायां ब्रह्महत्यायां युज्यते नात्र संशयः. एतदपि उक्तं शास्त्रेषु. यदा ऋतुकालः भवति तदानीं यदा स्त्रीणाम् इच्छा जागर्ति तदानीं शास्त्रोक्तप्रकारेण स्त्रीणां समागमः यदि क्रियते तर्हि उत्तमं फलम् उपलभ्यते. ऋतुकालेपि स्वस्त्रीगमनं यः न करोति, परस्त्रीं प्रति गच्छति अथवा न गच्छति वा परस्त्रीमपि, परन्तु स्वस्त्रीगमनं न करोति चेत् तदानीं पराशराः दोषं वदति. कः यः पुरुषः
समीपे स्थित्वापि ऋतुस्नातां भार्यां न संगच्छते सः भयंकर ब्रह्महत्या पापं प्राप्नोति इति उच्यते। एतस्मिन् विषये नास्ति संशयिति लेशः इत्यपि उक्तवान्। विद्यते नात्र संशयः इति। सन्निधिग्रहणात् असन्निधानेन दोषः सन्निधानेऽप्यशक्तश्चेत् दोषो न इत्याह देवलः। यदि सन्निधौ भवति तर्हि अवश्यं स्वस्त्रीगमनम् आवश्यकम् इत्युक्ते कदाचित् पुरुषः अथवा कदाचित् स्त्री वा रुग्णः भवति, अयं रुग्णः भवति, ज्वरेण बाधितः मानसिकस्थितिः सम्यक् न भवति, कदाचित् ऋतुकालः सम्प्राप्तः, तदानीं स्त्रीसंयोगः करणीयः इति नियमो नास्ति। तदेव उच्यते सन्निधिग्रहणात् असन्निधानेन दोषः। यदि सन्निधौ भवति भर्ता, यः कोऽपि तस्य दोषो नास्ति, मानसिकदोषो नास्ति, भौतिकदोषोऽपि यदि न भवति तर्हि स्त्रीगमनं करणीयं। सन्निधाने भवति, प्रवासं प्रति कदाचित् गतवान् स्यात्, तदानीं किं करणीयं, कथं वा स्त्रीगमनं कर्तुं शक्यते इति चेत् ऋतुकाले पुरुषः स्त्रीसङ्गं कृतवान् वा न कृतवान्, एवं चेत् ब्रह्महत्यादोषः भवति वा न भवति। असन्निधाने दोषः नास्ति। सन्निधाने सत्यपि पुरुषः यदि अशक्तश्चेत् ज्वरादिना बाधितश्चेत् तदानीं तस्य दोषः नास्ति। तदेव उच्यते यः स्वदारान् ऋतुस्नातान् स्वस्थः सन्नोपगच्छति भ्रूणहत्याम् अवाप्नोति प्रजा प्राप्तापि नश्यति इति उच्यते। यः स्वदारान् ऋतुस्नातान्, ऋतुकाले स्थिता या स्वस्त्री वर्तते पत्नी, तां यदि न उपगच्छति, अयमपि स्वस्थः रोगादिना नैव बाधितः, तदानीं यदि न गच्छति चेत् भ्रूणहत्याम् अवाप्नोति, प्रजा प्राप्ता अपि नश्यति इति उच्यते। कदाचित् दोषः भवति, गर्भहत्याख्यं पापं सः अवाप्नोति, अनन्तरं कदाचित् सन्ततिः प्राप्ता वर्तते, सा सन्ततिरपि नश्यति। अतः यः अस्वस्थः भवति चेत् ऋतुकाले भार्यागमनं मास्तु। यदि स्वस्थः भवति चेत् यत्किमपि कारणं नास्ति चेत् स्वस्थगमनं करणीयम् इत्युक्तम्। स्वस्थग्रहणात् व्याधितस्य न दोषः, तदेव उक्तम्। स्वस्थ इति उल्लेखात् श्लोके यः व्याधितो वर्तते तस्य अगमने स्वस्त्री अगमने दोषो नास्ति। यतः स एव आह बद्धप्रवासी रोगी वा यस्तु भार्यां गच्छति ऋतुकालेऽपि न भ्रूण हत्या दोषोऽस्य विद्यते इति उच्यते। बन्धनं भवति अस्माकं, स्त्री अत्रैव वर्तते, अस्माकं बन्धनं भवति, अथवा नियमबद्धः भवति, व्रतादिकं सः स्वीकृतवान् अस्ति, तदानीं किं करणीयम्? अतः कश्चन निर्बन्धः, व्रतादिनिर्बन्धः यदि वर्तते, अथवा परस्थलं प्रति गतः स्यात्, रोगग्रस्तो वा, एतेषां पुरुषाणां पुनः ऋतुकालेऽपि भार्यागमनं दोषाय न भवति इति। कदाचित् आनुकूल्यं न भवति चेत् स्वभार्यायाः आगमनेऽपि तस्य शिशुहत्यादोषः न भवति इति उक्तम्। अनन्तरम् अनृतौ यः स्वस्त्रियं गच्छेत् तस्य पापं महद् भवेत्। अनृतौ ऋतुकालम् अतिक्रम्य 16 दिनानि उपलब्धानि, तदतिक्रम्य यदि सः पुरुषः स्वस्त्रीं प्रति गच्छति तर्हि पापं महद् भवेत् इत्युच्यते। अर्थात् अस्माकं
प्राचीनैः सर्वम् आलोच्य लिखितं वर्तते। अति सर्वत्र वर्जयेत् इति वर्तते। अतिभोगः नैव करणीयः, अत्याहारः नैव, अतिनिद्रा नैव, अति सर्वत्र वर्जयेत्। अतः एव तावत्कालम् एवं करणीयम् इत्युच्यते। अतः सर्वं लिखितं तैः। ऋतौ न उपैति यो भार्याम् अनृतौ यश्च गच्छति। ऋतुकाले भार्यां प्रति न गतवान्, अनृतुकाले अनृतौ तु सः गतवान्। तुल्यमाहस्तयोः पापम् अयोनौ यश्च सिञ्चति। अतः तयोः पापं तुल्यं भवति। अपि च स्वकीयं वीर्यं पुनः निर्जीवपदार्थेषु यदि वीर्यसेचनं करोति तर्हि भ्रूणहत्या पापम् आप्नोति इत्युच्यते। एतत् सर्वं कस्य? गृहस्थस्य एव, वैदिकानां ब्रह्मचारिणां कृते नास्ति। नृतावपि यच्चेत् स्त्रीणां कामो भवेत् यदि, अत्र याज्ञवल्क्यः ऋतुकालातीतः, परन्तु अयम् अत्यन्तं कामेन आविष्टः, तदानीं किं कुर्यात्? यथा कामी भवेद्वापि स्त्रीणां वरमनुस्मरन् स्वदारनिरतश्चैव स्त्रियः रक्त्याः यतस्मृताः। कदाचित् यदि स्त्रीणाम् अतिकामः भवति, पुरुषमिच्छन्ति ते यदा, तदा किं ऋतुकालः अतीतः, स्त्रीणाम् इच्छा वर्तते, किं करणीयम् इति चेत् ऋतुकालाभावेपि स्त्रीणां यदि कामः भवति पुरुषसमागमं प्रति, तदानीं पुरुषः स्वस्त्रीं गच्छेत् इति वर्तते। पापं न भवति। यतः स्त्रीणां कृते देवता वरः वर्तते एवम्। अतः अस्माभिः ऋतुकालमतिकृत्य स्त्रीगमनं क्रियते चेत् पापम् इत्युक्तम्। तेषां ऋतुकालमतीत्य यदि पुरुषसमागमं कर्तुमिच्छति तस्याः पापं नास्ति वा इति चेत् नास्ति। यतः देवतानां विशेषरूपेण तेषां वरं वर्तते इति उच्यते। अतः तत्स्मृत्य पुरुषः स्त्रीं यदा तस्याः अपेक्षा भवति तस्याः भोगेच्छां पूरयितुम् अयं शक्तो भवति। तदानीं पुरुषस्य स्त्रीणां वा दोषः नैव समुत्पद्यते। तथापि पुरुषः स्त्रीं यदि कामयति तदानीं स्वपत्न्याम् एव सः आसक्तो भवेत्। यदा पत्नी कामयति तदानीं तस्याः इच्छाम् अयं पूरयितव्यम् इत्युच्यते। तस्याः मनःखेदः यथा न भवति तथा अशास्त्रीयमार्गः इति यद्भवति तं मार्गम् अनुसृत्यापि स्त्रीणां मनसि क्लेदं न जनयेत् इत्युच्यते। अतः पत्नी रक्षणार्थं ऋतुकालभिन्नकालेपि समागमः यदि क्रियते दोषः न भवति इति याज्ञवल्क्यः उवाच। एतत् कुतः उच्यते इति चेत् युगाचार्यैः उच्यते, भिन्नधर्माश्च पदार्था निखिला अपि। सर्वे पदार्थाः अत्यन्तं भिन्नाः, भिन्नधर्माश्च। एकस्मिन् वृक्षे एककोटिपरिमितं कदाचित् पर्णानि स्युः, परन्तु एकमपि पर्णम् अपरपर्णस्य पूर्णरूपेण सदृशं न भवति। सर्वं भिन्नं भिन्नं एव भवति। एवं पुरुषाणां विषये स्त्रीणां विषये सर्वत्रापि स्वभावभेदः अत्यन्तं भासते अस्माकम्। अतः कासाञ्चित् स्त्रीणां पुनः अतिकामः भवेन्नाम
दोषः इति नास्ति। यदि अतिकामः भवति कस्याश्चित् स्त्रियः, सा ऋतुकालम् अतीतवती, अथापि पुरुषसंभोगम् इच्छति चेत् किं करणीयम् इति चेत्, तस्य पतिः पत्न्याः इच्छां पूरयेत् इत्येव उच्यते। अन्यथा किं भवति? अन्यपुरुषम् अनुसृत्य सः गच्छति, तदानीं दोषः भवति। अतः स्त्रीणां विषये पुनः ऋतुकालः न भवेदपि यदा इच्छा भवति स्त्रीणां तदा पुरुषः तस्य सहकारं करोति। कर्तव्यं, पुरुषेण कर्तव्यम् इत्युच्यते। सुदारभूतश्चैव, अतएव अत्र लिख्यते स्त्रियः रक्ष्याः। अतः एतादृशरूपेणापि स्त्रीणां रक्षणं करणीयम्, अन्यथा स्त्रियः रक्ष्याः न भवन्ति, अन्यत्र गच्छन्ति, तदानीं महान् दोषः भवत्येव। तथा च श्रुतिः एवं वर्तते, स्त्री संसदमुपासीदत् अस्यै ब्रह्महत्यायै तृतीयं प्रतिगृह्णीतेति ता अब्रुवन् वरं वृणीमहे ऋत्वियात् प्रजां विन्दामहे कामम् आविजनितोः संभवामि हि तस्मात् ऋत्वियात् स्त्रियं प्रजां विन्दन्ते कामम् आविजनितोः संभवन्ति वारे वा अरे वृतं हि आसां स्त्रिये तृतीयं ब्रह्महत्यायै प्रत्यगृह्णात् सा मलवद्वासाभवत् तस्मात् मलवद्वाससा न संवदेतीति इत्यादिकं श्रुतौ एव उक्तम्। अस्याः इति चेत् इदानीं सः नाम इन्द्रः स्त्री संसदम् उपासीदत्, स्त्रीणां सभां प्रति गतवान्। सभा नाम किं? स्त्री समूहं प्रति गतवान्। कुत्रचित् स्त्रीणां समूहः सञ्जातः, परस्परं चर्चां कृतवत्यः तत्र स्त्रियः। तादृशस्त्रीसभां प्रति अयमिन्द्रः गतवान्। अस्यै ब्रह्महत्यायै तृतीयं प्रतिगृह्णीत इति उक्तवान्। अर्थात् यदा इन्द्रः वृत्रासुरम् अहनत् जगान, तदानीं ब्रह्महत्या इन्द्रं प्रति आगत्य इन्द्रं स्वीकर्तुं ब्रह्महत्या प्रयत्नं करोति। तदानीम् इन्द्रः किं कृतवान्? या ब्रह्महत्या वर्तते तां ब्रह्महत्यां भागत्रयं कृत्वा एकैकस्य कृते दत्तवान्। तदानीं स्त्रीसमूहं प्रति आगतवान्। तत्र स्त्रीसमूहः आसीत्। तत्र अस्यै ब्रह्महत्यायै इयं या ब्रह्महत्या वर्तते ताश ब्रह्महत्याम् अर्थात् तृतीयं भागं प्रतिगृह्णीत इत्युक्तवान्। ब्रह्महत्यायाः तृतीयं यः भागः वर्तते तं भागं प्रतिगृह्णीत इति इन्द्रः अवोचत्। तदानीं ताः अब्रुवन्, स्त्रियः तदानीम् उक्तवन्तः, वरं वृणीमहे, वयं स्वीकर्तुं वयं सन्नद्धाः ब्रह्महत्यां, परन्तु वरं वृणीमहे, वरं किञ्चित् देयं भवति, एवं चेत् अस्माभिः स्वीक्रियते ब्रह्महत्या इत्युक्तम्। कः वरः इति चेत् ऋत्वियात् प्रजां विन्दामहे। ऋतुकाल अभिगामी यः पतिः वर्तते तेन प्रजां विन्दामहे, सन्ततिं वयं यथा अस्माभिः प्राप्तुं शक्यं तथा भवेत्।
अनन्तरम् इति उक्तम् अर्थात् अस्माकम् उत्तमसन्ततिः अस्माकं भवेत् इति उक्त्वा पुनः वदन्ति ब्रह्महत्यायाः स्वीकरणम् अस्माभिः क्रियते तदर्थं विजनितोः प्रसवादपि प्रसवपर्यन्तमपि कामं सम्भवामः यावत्कालं वयं प्रसवं कुर्मः प्रसूतिं कुर्मः शिशोः प्रसूतिर्भवति तावत्पर्यन्तमपि अस्माकं पुरुषभोगः भवेत् इति वरं प्राप्तवत्यः आमिति उक्तवान् कः इन्द्रः कामं सम्भवामः इष्टपूर्तिं वयं प्राप्नुवामः इति उक्तवत्यः तस्मात् ऋत्व्यात् ऋतुकाले पुरुषः गमनं करोति स्त्रीगमनं करोति तेन पुरुषेण स्त्रियः प्रजां विन्दन्ते अत एव सन्ततिं प्राप्नुवन्ति इति कश्चन वर्णः अनन्तरं विजनितोः प्रसवपर्यन्तमपि कामं सम्भवन्ति यथेष्टं कामं ते अनुभवन्ति स्त्रियः आसां स्त्रीणां मध्ये ब्रह्महत्यायाः तृतीयः भागः ब्रह्महत्यायै तृतीयम् अर्थात् ब्रह्महत्यायाः तृतीयः यः भागः वर्तते सः भागः ताभिः स्त्रीभिः वृतं वा स्वीकृतं सः भागः स्वीकृतः इति उच्यते तृतीयं वृतं वा स्वीकृतम् अतः हे हि एतत् सर्वं निश्चयः प्रत्यगृह्णन् अर्थात् स्त्रियः ब्रह्महत्यायाः एवं भागं स्वीकृतवन्तः सा स्त्री मलवद्वासा अभवत् दोषः कः इदानीं यदा ब्रह्महत्यायाः स्वीकरणं तया कृतं वरञ्च स्वीकृतं स्त्रीभिः ब्रह्महत्यायाः दोषः कः स्त्रीषु इति चेत् मलवद्वासाः अभवत् रजोदर्शनं तेषां समुत्पन्नम् अर्थात् रजोदर्शनेन तद्वस्त्रं मलिनमभूत् इत्येव अर्थः तस्मात् मलवद्वाससा मलवद्वासः इति उच्यते अर्थात् रजोदर्शनम् इत्यर्थः रजोदर्शनेन यदा मलिनवस्त्रा भवति स्त्री तदानीं पुनः एतद् अस्माभिः चिन्तनीयम् एतत् अस्माभिः अवश्यं श्रोतव्यं तदानीं पुनः शास्त्रेषु किम् उक्तं न संवदेत सम्भाषणमपि न करणीयम् या स्त्री मलवद्वाससा भवति तया साकं सम्भाषणं ब्राह्मणानां निषिद्धम् इति अन्ये कर्तुं शक्नुवन्ति वा स्त्रीणां कर्तुं शक्यते पुरुषाणां पुनः तया साकं सम्भाषणं न भवति इदानीं देवपूजा प्रवर्तते अस्माकं गृहे एव माता भवति अन्या भवति भगिनी वा भवति मलवद्वाससा सा तदानीं तया साकम् अस्माभिः सम्भाषणं न करणीयं पत्नी भवति तया साकं सम्भाषणं न भवेत् यत् कुतः उच्यते प्रकृतिः अस्माकं भवति इति अर्थात् अस्माकं प्राचीनैः एतत् सर्वम् आलोचितं किम् आलोचितं यदि सम्भाषणं क्रियते तर्हि तदानीम् अपि कदाचित् सा अत्यन्तं कामाविष्टा भूत्वा बहु याचनां यदि करोति चेत् रोदनं करोति चेत् भवतु नाम मलवद्वाससा अथापि मम संभोगे इच्छा वर्तते इति यदि सा अतिवदेत्
अतः किं कृतम् अस्माभिः अस्माकं प्राचीनैः तया साकं सम्भाषणं न करणीयम् इत्युक्तम्। सम्भाषणे कृते चेदेव उत्तरत्र किं भवति इति कः वा जानाति। इदानीं भोजनप्रसङ्गे शिशुमौनं समाचरेत् इति उक्तं। देवपूजाप्रसङ्गे भोजनप्रसङ्गे मौनं समाचरेत्। यतः आरम्भे पुनः अत्यन्तं योग्यरूपेण सम्भाषणं प्रवर्तते। हासः भवति, हास्यरसः सर्वत्र प्रसरते। अनन्तरं कदाचित् यद् न वक्तव्यम् आसीत् तद्वाक्यं यदि मुखात् निर्गतं भवति वाक्यं, तर्हि अन्येषां क्रोधः भवति। तत्रैव कलहः जायते, क्रोधः जायते। अस्माकं पुरतः यद्यत् पात्रं वर्तते तानि पात्राणि पुनः किं भवन्ति, आकाशे इतस्ततः वेगेन सञ्चरन्ति। अतः तथा न भवेत् इति दृष्ट्या आरम्भे एव अस्माकं प्राचीनैः किं कृतं, भोजनकाले सम्भाषणं नास्ति, केवलं भगवत्स्मरणम्। आचार्य भगवत्स्मरणं हा एकः अग्निहोत्रम्। प्रश्नः आसीत् तत्र यत् श्रुतिषु एतदपि वर्तते वा यत् एकसार्धं भोजनं न गृह्णीय, पतिपत्नीनाम् एकसार्धं भोजनं नास्ति इति अपि विधानं वर्तते। नास्ति नास्ति। एक एक यतः पतिभोजनानन्तरमेव पत्नी, अत्र कर्णाटकप्रदेशे तथा वर्तते, पत्नी किं करोति, यस्मिन् पात्रे पतिः भुक्तवान् वर्तते तदेव पात्रं स्वीकृत्य तत्रैव अन्नादिकं तत्र निक्षिप्य अनन्तरं सा भोजनं आम्। तथा करोति। न इत्युक्ते आचार्य एक स्मृतिषु कश्चन उक्तवान् यत् तत् श्लोको वर्तते नाश्नीयात् भार्यया सार्धं नैनामीक्षेत चाश्नतीम् इति। तर्हि नाश्नीयात् भार्यया सार्धम् इति उक्तं किल। अतः एव भार्यया साकं भोजनं न भवेत् इति। यतः भार्या यतः किं भवति, कदाचित् अत्यन्तं क्षुत्बाधः पत्युः भवेत्। यदि सार्धं क्रियते तर्हि अधिकं भोक्तुं नैव शक्नोति किम् आचार्य? अधिकं भोक्तुं नैव शक्नोति सः। आम्। तदर्थमपि निक्षेपणं भवेत्येव। तस्याः आवश्यकमिति। अतः पति यः वर्तते तस्य भोजन अनन्तरमेव यदवशिष्टं वर्तते तदेव सः स्वीकरोति। अन्यदपि अनन्तरं किञ्चित् कृत्वा सा स्वीकर्तुमपि शक्नोति। यदि एकदैव भोजनं भवति तर्हि यदि भोजने आहारस्य न्यूनता भवति का गतिः तदा? उभयोरपि तृप्तिर्न जायते किल। पत्नीनां पुनः भर्तॄणां कृते आनयनम् अपि मुख्यं भवति। इदानीं कालव्यत्यासः वर्तते। इदानीं यतः पूर्वं किमासीत्, पत्नी गृहे एव आसीत्, तदा तदा किञ्चित् किञ्चित् सा स्वीकरोति आहारं। तस्याः आहारविषये क्षुदपि न बाधते। परन्तु पतिः किं क्षेत्रं प्रति गच्छति, तत्र मध्याह्नकालपर्यन्तं वा अपराह्नकालपर्यन्तं वा सः तत्र अधिकश्रमं स्वीकृत्य कर्मविधाय यदि प्रत्यागच्छति तदानीं पत्न्या साकं भोजनम् इति यदि किञ्चिदेव अवशिष्टं भवति चेत् कथं वा भोक्तुं शक्यते उभयोः इत्यादिकं सर्वम् आलोचितम् अस्माकं प्राचीनैः। तदेव मया वारं वारम् उच्यते, यद्यद् अस्माकं प्राचीनैरुक्तं किल तदत्यन्तं समीचीनं भवति। एतस्मिन् काले किं भवति, पत्नी अपि कार्यार्थं गच्छति, पतिः यः वर्तते तस्मादपि अधिकतया पत्नी एव सम्पादनं करोति चेत् इदानीं कष्टं भवति। अतः इदानीं किं क्रियते,
एकत्र स्थित्वा यथेष्टं सहैव भोजनं कुर्वतः एवं तथा वर्तते। आचार्य किन्तु विशेषदोषः एकम् इति नास्ति, विशेषदोषः इति न भवति। अन्यत्र एतदपि दत्तं वर्तते यत् अवीर्यवत् पत्यं भवति इति अपि कुत्रापि। एवं तदेव तदेव पतिं प्रति अधिकतया भोजनं नैव न ददाति चेत् तस्य कथं वा शक्तिः वर्धते। हा? एतदपि वर्तते, भवान् शृणोतु। स्त्रियः वर्तन्ते किल, ते पुरुषादपि द्विवारं वा त्रिवारं वा अधिकतया भोक्तुं समर्थाः, आहारं स्वीकर्तुं चाणक्यः समर्थाः। अतः चाणक्यः वदति। एवम् अतः अतः यदि एकत्रैव स्थित्वा एकदैव यदि भोजनं कुर्मः, भागत्रयं सा स्वीकरोति, एक एव भागः अस्य प्राप्नोति, तद् न भवति, वीर्यमेव न वर्धते अस्य अनन्तरम्। अत एव तथा न भवेत् इति प्राचीनानाम् इयं व्यवस्था वर्तते। हरये नमः।